स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रभ्यः अद्य वयम वकस्य प्रतिकारः इति पाठस्य अभ्यासं संपादयामः वेलकम टू आल स्टूडेंट्स टू द ऑनलाइन क्लासेस टुडे इन द क्लास 6th वी आर डिस्कसिंग द एक्सरसाइजस ऑफ द लेसन वकस्य प्रतिकारः Prathamaha abhyasah Uchcharanam kurta First exercise is just Uchcharanam kurta This exercise will help you to enrich your vocabulary in the new language that you are learning That is the Sanskrit So Sanskrit always makes you to learn perfectly And it makes you to learn with the clear pronunciation That is very important इदानीम् उच्चारणं कुरुता यत्र तत्र कुत्र अत्र अन्यत्र यत्र तत्र कुत्र अत्र अन्यत्र यदा तदा कदा एकदा यदा तदा कदा एकदा च अपि अद्य श्वः ह्यः प्रातः अद्य अपि अद्य श्वः ह्यः प्रातः अहर्निशम् అధునా ఏవా కుత సాయం అహర్నిషం అధునా ఏవా కుత సాయం యత్రా వేర్ తత్రా దేర్ కుత్ర వేర్ This where and this where is very different. This is Jaha waha. Kutra is Kaha. Atra here. Anyatra elsewhere. Yada when. Tada then. Kada when. Here also. Yada is.

डे हेस्टर्डे इन द मॉर्निंग अहर्निशम अहर्निशम अहर्निश डे एंड नाइट द मोटो ऑफ बीएसएनएल अहर्निशम सेवा एल अहर्शम सेवामहे वि सर्व यू डे एंड नईट अहर्श अहीस मॉर्निंग निशम मीन अधुना

complete fill in the blanks first of all before doing let us know the meaning of the words given here adya today api also pratah in the morning kada when sarvada always adhuna now see

दिनेशः विद्यालयं गच्छति डेश् तेन सह गच्छामि दिनेश् गोस्ट् स्कूल् ऐ आल्सो गो अला वित् हिम् इस् इट् अहम् अपि देन् डेश् विज्ञानस्य युगः अस्ति Science era is this at present Adhuna. Vignanasya Yugaha Asti Atra Adhuna Adhya Ravivasaraha Asti today it is Sunday. Okay next Adhulikitanam Prashnanam Puttarani likhata.

बकः फर् बोत् द आन्सर् इस् बकः बकः शृगालाय भोजने किम् अयच्छत् क्रेन् इन् द फुड् वाट् इट् सर् वाट् डिट् इट् सर् इन् द लञ्च् बकः शृगालाय भोजने क्षीरोदनम् उत्तरं क्षीरोदनम् अयच्छत् शृगााल स्वभा कीदश वट इज नेचर आफ दिफक्स न कनि कूटिल स्वभाव उत्तर कुटिस्वभा चतुर्थ अभ्यास पाठा पदा चि्वा अधोलिखिता लिखता विलोम पद मीस अपोजिट यथा शत्रुः मित्रं सुखदं दुःखदं सुखदं दुःखदं शत्रुता मित्रता शत्रुता मित्रता अप्रसन्नः प्रसन्नः अप्रसन्नः प्रसन्नः दुर्व्यवहारः सद्व्यवहारः दुर्व्यवहारः सद्व्यवहारः सायं सायं प्रातः सायं प्रातः असमर्थः समर्थः असमर्थः समर्थः इति भवति मंजूषा तमुचित पदा चीज कथा पूरयत ई हों ऑफ यू नो दिस वेरी फेमस स्टोरी ऑफ दि क्रउ इंटेलिजेन्फ् दि क्रउ का चुराता चातुर्यटी लिखि सो बिफोर दट ई विल गिव यू द मीनिंग्स ऑफ् दि वर्ड्स विच गिवन हियर सो

Satisfied Upayam Idea Upayam means idea Patum to drink Swalpam little Itastataha here and there Pashanasya stones pashanam means stones.

एकदा एकः काकः पिपासितः आसीत् सः जलं पातुं डेश् अभ्रमत् हि वाण्टेड् टु ड्रिङ्क् द वाटर् सो हि वाण्डर्ड् डेश् हि वाण्डर्ड् हियर् अण्ड् देर् सः जलं पातुम् इतस्ततः अभ्रमत्

अतः सह सो ही असमर्थ डैश टू ड्रिंक द वाटर ही अनेबल टू ड्रिंक द वाटर सह जलम पातुम अनेबल जलम पातुम सो फिफ्थ ब्लैंक इज पातुम ही वाज अनेबल टू ड्रिंक द वाटर सह एकम डैश अचिन्तयत् सो हि थाट् हि थाट् अन ऐडिया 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 मीन्स् उपायं सो द देक्स्ट् ब्ला सः एकम् उपायम् अचिन्तयत् हि थाट् अन् ऐडिया सः डेश् खण्डानि घटे अक्षिपत् सो हि हेस् द दीसस् Of dash into the pot. Pieces of stones. That is Pashanasya. Saha Pashanasya khandani Gate akshipat, Evam Kramena Gatasya Jalam Dash Agatam. So slowly the water in the pot came dash, that is up. Came up is

By hard work only, you will get works. Karyani. Parishramena eva karyani siddhyanti. By your hard work only, the work will get over. Natu manorathehi Not by the wishes. If you simply wish, your work will not get done. So, you have to work hard. So, the final exercise is there. We will finish in a minute. तत्सम शब्दान लिखता सीआर शुगाल कौवा काक मक्खी मक्षिका मक्खी मक्षिका बंदर वान बंदर वान बगुला बकह बगुला बक चोंच चंचु चोंच चंचु बीक नाक नासिका नाक नासिका ओके विद दिस वी हैव कंप्लीटेड द एक्सरसाइज ऑफ दिस बकस्य प्रतिकार बहुत शुभ दिनम भवतु अनुदिनम धन्यवाद